अथ श्री गोवर्धन अष्टकम्। कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि। शक्रस्य यः प्राप बलिं स साक्षात्। गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्य। सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन्। गोवर्धनो मे दिशतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने। श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टम्। स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः। आलोलयन् खेलति चारुसौश्री गोवर्धनो मे दिशतामभीष्टम्। कस्तूरिकाभिः सहितं किमत्रे त्यूहं प्रभो स्वस्य मुहुर्वितन्वन्। नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम्। वंशप्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः। यान्त्यो लभन्ते न हि विस्मिताः सौ गोवर्धनो मे दिशतामभीष्टम्। यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः। कृष्णो हि राधानुगलो बभौ सौ गोवर्धनो मे दिशतामभीष्टम्। विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि। यमेव सप्रेम निजे सयोः श्री गोवर्धनो मे दिशतामभीष्टम्। एतत्पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः। श्रीराधिका माधवयोः पदाब्ज दास्यं स विन्देदचिरेण साक्षात्। कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि। शक्रस्य यः प्राप बलिं स साक्षात्। गोवर्धनो मे दिशतामभीष्टम् स्वप्रेष्ठहस्ताम्बुजसौकुमार्य। सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन्। गोवर्धनो मे दिशतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने। श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टम्। स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः। आलोलयन् खेलति चारुसौश्री गोवर्धनो मे दिशतामभीष्टम्। कस्तूरिकाभिः सहितं किमत्रे त्यूहं प्रभो स्वस्य मुहुर्वितन्वन्। नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम्।
वंश प्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मिताः सो गोवर्धनो मे दिशतामभीष्टम् यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ सो गोवर्धनो मे दिशतामभीष्टम् विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः श्री गोवर्धनो मे दिशतामभीष्टम् एतत् पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम् स्वप्रेष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टम् स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसौश्री गोवर्धनो मे दिशतामभीष्टम् कस्तूरिकाभिः सहितं किमत्रे त्यूहं प्रभो स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम् वंश प्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मिताः सो गोवर्धनो मे दिशतामभीष्टम् यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ सो गोवर्धनो मे दिशतामभीष्टम् विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः श्री गोवर्धनो मे दिशतामभीष्टम् एतत् पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम् स्वप्रेष्ठहस्ताम्बुजसौकुमार्य
सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहायत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टम् स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसौश्री गोवर्धनो मे दिशतामभीष्टम् कस्तूरिकाभिः सहितं किमत्रे त्यूहं प्रभो स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टम् वंशप्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मिताः सो गोवर्धनो मे दिशतामभीष्टम् यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ सो गोवर्धनो मे दिशतामभीष्टम् विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजे सयोः श्री गोवर्धनो मे दिशतामभीष्टम् एतत् पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम् स्वप्रेष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहायत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टम् स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसौश्री गोवर्धनो मे दिशतामभीष्टम् कस्तूरिकाभिः सहितं किमत्रे त्यूहं प्रभो स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टम् वंशप्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मिताः सो गोवर्धनो मे दिशतामभीष्टम् यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः
कृष्णो हि राधानुगलो बभौ स गोवर्धनो मे दिसतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजे सयोः श्री गोवर्धनो मे दिसतामभीष्टम् एतत् पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिसतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिसतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिसतामभीष्टम् स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसौश्री गोवर्धनो मे दिसतामभीष्टम् कस्तूरिकाभिः सहितं किमत्रे त्यूहं प्रभो स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिसतामभीष्टम् वंशप्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मिताः सो गोवर्धनो मे दिसतामभीष्टम् यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ स गोवर्धनो मे दिसतामभीष्टम् विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजे सयोः श्री गोवर्धनो मे दिसतामभीष्टम् एतत् पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिसतामभीष्टम् स्वप्रेष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिसतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री
गोवर्धनो मे दिशतामभीष्टं स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसौस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः सहितं किमत्रे त्यूहं प्रभो स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मिताः सो गोवर्धनो मे दिशतामभीष्टं यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ सो गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजे सयोः श्री गोवर्धनो मे दिशतामभीष्टं एतत्पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसौस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः सहितं किमत्रे त्यूहं प्रभो स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मिताः सो गोवर्धनो मे दिशतामभीष्टं यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ सो गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजे सयोः श्री गोवर्धनो मे दिशतामभीष्टं
एतत् पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टम् स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसौश्री गोवर्धनो मे दिशतामभीष्टम् कस्तूरिकाभिः सहितं किमत्रे त्यूहं प्रभो स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धैः गोवर्धनो मे दिशतामभीष्टम् वंशप्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मिताः सौ गोवर्धनो मे दिशतामभीष्टम् यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ सौ गोवर्धनो मे दिशतामभीष्टम् विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजे सयोः श्री गोवर्धनो मे दिशतामभीष्टम् एतत् पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम् स्वप्रेष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टम् स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसौश्री गोवर्धनो मे दिशतामभीष्टम् कस्तूरिकाभिः सहितं किमत्रे
त्यूहं प्रभो स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मिताः स गोवर्धनो मे दिशतामभीष्टं यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः श्री गोवर्धनो मे दिशतामभीष्टम् एतत् पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्य सुखानुभूतेरतिभूविवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा शरः श्वशुषमीर्हस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसौश्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः सहितं किमत्रे त्यूहं प्रभो स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्म दिदृक्षवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मिताः स गोवर्धनो मे दिशतामभीष्टं यत्रैव गङ्गामनुना विराधाम् आरुह्य मध्ये तु निमग्ननौकः कृष्णो हि राधानुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः श्री गोवर्धनो मे दिशतामभीष्टम् एतत् पठेद्यो हरिदासवर्य महानुभावाष्टकमार्द्रचेताः श्रीराधिका माधवयोः पदाब्ज दास्यं सविन्देदचिरेण साक्षात्